आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका रिंकू जोशी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी तिसृणाम् अर्धचालक परियोजनानां शिलान्यासं कृतवान्। अभिव्यक्तवान् च यत् भारतम् अग्रिमेषु दिवसेषु अर्धचालक विनिर्माण क्षेत्रे वैश्विकरूपेण अग्रगण्यं भविष्यति। केन्द्रेण 3 लाख परिशिक्षु आवेदनैः सह राष्ट्रिय कैडेट कोर NCC इत्यस्य विस्तारणम् अनुमोदितम्। अद्य हरियाणा राज्यस्य नवचितः मुख्यमन्त्री नायाब सिंह सैनी विश्वासमतं विजितवान्। प्रशासनेन सूचितं यत् प्रतिवर्षं सितम्बर मासस्य 17 दिनाङ्कं हैदराबाद स्वाधीनता दिवसस्य रूपेण आचरिष्यते। सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः अद्य नवदिल्ल्याम् आकाशवाणी समाचार DD न्यूज चेत्येतयोः संशोधित आन्तर्जालिक पटलानाम् अनावरणं कृतवान्। अपि च महिला क्रिकेट प्रीमियर लीग इति प्रतिस्पर्धायाम् अद्य सायं दिल्ल्याः अरुण जेटली क्रिकेट क्रीडाङ्गणे डेल्ही कैपिटल्स गुजरात टाइटन्स दलं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी आशाम् अभिव्यक्तवान् यत् भारतम् अग्रिमेषु दिवसेषु अर्धचालक विनिर्माण क्षेत्रे वैश्विकरूपेण अग्रगण्यं भविष्यति। अपि च चतुर्थे उद्योग क्षेत्रे अग्रे वर्धितुं सज्जं वर्तते। अद्य असौ दृश्य श्रव्य परान्तर्जालीय माध्यमेन 1.25 लक्षकोटिरूप्यकाणां तिसृणाम् अर्धचालक परियोजनानां शिलान्यासं कृतवान्। एतासु परियोजनासु गुजरात राज्यस्य धोलेरा विशेष निवेश क्षेत्रे देशस्य प्रथमं वाणिज्यिक अर्धचालक केन्द्रम्, असमस्य मोरीगांव क्षेत्रे बाह्यस्रोत अर्धचालक असेम्बली इति परीक्षण सौविध्यानि, गुजरातस्य साणनन्द क्षेत्रे बाह्यस्रोत परीक्षण सौविध्यानि च सम्मिलितानि सन्ति। प्रधानमन्त्रिणा निगदितं यत् अर्धचालक उद्योगैः युवानः लाभान्विताः भविष्यन्ति। असौ अग्रे निगदितवान् यत् अल्पमूल्यकं विनिर्माणं भारतम् आत्मनिर्भरम् आधुनिकं च निर्मास्यति, येन हि अस्य देशस्य नवयुवकैः उद्घाटितान् अवसरान् प्रति स्वीय सम्भावनाः अन्वेष्टितव्याः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रधानमन्त्री सामाजिक उत्थान रोजगार आधारित जनकल्याण PM सूरज इत्यस्य राष्ट्रिय पटलस्य अनावरणं कृतवान्। अपि च वञ्चित समुदायानां 1 लाख उद्यमिभ्यः ऋण सहायताम् अनुमोदितवान्। असौ दृश्य श्रव्य परान्तर्जालीय माध्यमेन अनुसूचित जाति परान्तर्जालीय माध्यमेन निम्नवर्ग स्वच्छ कार्यकृतीन् समेत्य विभिन्नानां सर्वकारीय योजनानां लाभार्थिभ्यः सह संवादं विहितवान्। रक्षामन्त्रिणः राजनाथ सिंहेन राष्ट्रिय कैडेट कोर इत्यस्य विस्तारस्य प्रस्तावस्य अनुमोदनं कृतम्। विज्ञप्त्यानुसारेण एतत् विस्तारणं देशस्य शैक्षणिक संस्थानेषु NCC इत्यस्य अभ्यर्थनपूर्णम् अस्ति। मन्त्रालयेन उक्तं यत् विस्तारयोजनायाः एकः महत्वपूर्णः पक्षः अस्ति पूर्वसैनिकान् NCC इत्यस्मिन् प्रशिक्षकरूपेण नियोजनम् इति। तत्र इदमपि उक्तं यत् एषः उपक्रमः अमृत पीढ़ी इत्यस्य प्रेरितानाम् अनुशासितानां देशभक्तानां च यूनाम् आधारं विस्तारयिष्यति, ये विकसित भारतस्य लक्ष्यं प्राप्तुं योगदानं दास्यन्ति। हरियाणा राज्यस्य नवचितः मुख्यमन्त्री नायाब सिंह सैनी अद्य विश्वासमतं विजितवान्। असौ साम्प्रतिके समये राजनीतिक घटनाक्रमस्य अनन्तरम् एकस्मिन् विशिष्ट विधानसभा सत्रावधौ आयोजिते शक्ति परीक्षणे अद्य विश्वासमतम् इदम् अधिगतम्। गृहमन्त्रालयेन सूचितं यत् प्रतिवर्षं सितम्बर मासस्य 17 दिनाङ्कं हैदराबाद स्वाधीनता दिवसस्य रूपेण आचर्यते। निर्गतायाम् आधिकारिक सूचनायां मन्त्रालयेन उक्तं यत् हैदराबादस्य यूनां मनसि देशभक्तेः भावं सञ्चारयितुं स्वाधीनता युद्धस्य वीरगतानां सैनिकानां स्मरणार्थं च निर्णयोऽयं स्वीकृतः अस्ति।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः अद्य नवदिल्ल्याम् आकाशवाणी समाचार DD न्यूज़ चेत्येतयोः संशोधित आन्तर्जालिक पटलानाम् अनावरणं कृतवान्। श्री ठाकुरः नूतनस्य AIR इति चलदूरभाषीय तन्त्रांशे अथ अनुप्रयोगस्य विमोचनम् अपि कृतवान्। प्रसारणार्थं प्रसारभारत्या विनिमयीकृतस्य श्रव्याङ्कनस्य शब्द इत्येतस्य अपि अनावरणं कृतवान्। अत्रावसरे प्रवदन् श्री ठाकुरः अवदत् यत् दूरदर्शन आकाशवाणी एत्येतौ सार्वजनिक प्रसारकरूपेण अनेकानि वर्षाणि यावत् स्वीय सेवा प्रदानं कृतम्। स्वीय आन्तर्जालिक माध्यमेन एतौ प्रसारक माध्यमकौ देशस्य प्रत्येकस्मिन् कोणे स्थानीय भाषाणां विकासे महत्वपूर्णा भूमिकां निभालितवन्तौ। असौ अग्रे अकथयत् यत् प्रसारभारती अधुना समाचार संघटनेभ्यः विभिन्नः भाषासु श्रव्यदृश्य चलचित्र लिखित सामग्र्याः उपलब्धाः करिष्यन्ति। भूटानदेशीयः प्रधानमन्त्री दाशोत सेरिंग तोबगे इत्येषः श्वः आरभ्य भारतस्य 5 दिवसीया यात्रायाम् आयाति। अस्य वर्षस्य जनवरी मासे पदभार ग्रहणानन्तरं तस्य इयं प्रथमा वैदेशिक यात्रा वर्तते। विदेश मन्त्रालयेन कथितं यत् स्वीय यात्रावधौ भूटानदेशीयः प्रधानमन्त्री राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया सह मेलनं करिष्यति। प्रधानमन्त्रिणा च नरेन्द्र मोदिना सह द्वैपाक्षिक वार्तां विधास्यति। भूटानदेशीयः प्रधानमन्त्री शेरिंग तोबगे इत्येषः मुम्बई नगरं प्रत्यपि गच्छेत्। मन्त्रालयेन कथितं यत् भारत भूटान देशयोः सर्वेषु चरणेषु मैत्रीभाव समन्वयोः विश्वास सद्भावनायोः च पारस्परिक समन्वये अनुकरणीय सम्बन्धाः सन्ति। भूटानदेशीयस्य प्रधानमन्त्रिणः इयं यात्रा द्वयोरपि देशयोः सम्बन्धान् इतोपि सुदृढीकरिष्यति। अरुणाचल प्रदेशे विधानसभा निर्वाचनस्य सर्वेषां 60 प्रत्याशिनां सूची अद्य भारतीय जनता पार्टी दलेन प्रकाशिता। मुख्यमंत्री पेमा खांडू मुक्तो विधानसभा निर्वाचन क्षेत्रात् निर्वाचनं करिष्यति। अस्मिन् वर्षे जून मासस्य द्वितीये दिने वर्तमान राज्यसभायाः कार्यकालः समाप्तः भविष्यति। अन्ते क्रीडावार्ता। महिला क्रिकेट प्रीमियर लीग इति प्रतिस्पर्धायाम् अद्य सायं दिल्ल्याः अरुण जेटली क्रिकेट क्रीडाङ्गणे डेल्ही कैपिटल्स दलं गुजरात जॉयंट्स टाइटल दलं सम्मुखीकरिष्यति। प्रतिस्पर्धायाः अस्याः प्रसारणं सायं 7:30 भविष्यति। ह्यः जातायां प्रतिस्पर्धायां रॉयल चैलेंजर्स बेंगलुरु दलेन मुम्बै इंडियंस दलं स्तब्धशोभैः पराजितम्। अन्ते च मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी तिसृणाम् अर्धचालक परियोजनानां शिलान्यासं कृतवान्। अभिव्यक्तवान् च यत् भारतम् अग्रिमेषु दिवसेषु अर्धचालक विनिर्माण क्षेत्रे वैश्विकरूपेण अग्रगण्यं भविष्यति। केन्द्रेण 3 लाख प्रशिक्षु आवेदनैः सह राष्ट्रिय कैडेट कोर NCC इत्यस्य विस्तारणम् अनुमोदितम्। अद्य हरियाणा राज्यस्य नवचितः मुख्यमन्त्री नायाब सिंह सैनी विश्वासमतं विजितवान्। प्रशासनेन सूचितं यत् प्रतिवर्षं सितंबर मासस्य 17 दिनाङ्कं हैदराबाद स्वाधीनता दिवसस्य रूपेण आचरिष्यते। अपि च महिला क्रिकेट प्रीमियर लीग इति प्रतिस्पर्धायाम् अद्य सायं दिल्ल्याः अरुण जेटली क्रिकेट क्रीडाङ्गणे डेल्ही कैपिटल्स दलं गुजरात जॉयंट्स दलं सम्मुखीकरिष्यति। इति वार्ताः।